ॐ देवी चन्द्रघण्टायै नमः। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। पिण्डज प्रवरारूढा चण्डकोपास्त्रकैर्युता। प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। आपदुद्धारिणी त्वमहि आद्या शक्तिः शुभपरम्। अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं। धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं। सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। पिण्डज प्रवरारूढा चण्डकोपास्त्रकैर्युता। प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। आपदुद्धारिणी त्वमहि आद्या शक्तिः शुभपरम्। अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं। धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं। सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। पिण्डज प्रवरारूढा चण्डकोपास्त्रकैर्युता। प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। आपदुद्धारिणी त्वमहि आद्या शक्तिः शुभपरम्। अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं। धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं। सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। पिण्डज प्रवरारूढा चण्डकोपास्त्रकैर्युता। प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। आपदुद्धारिणी त्वमहि आद्या शक्तिः शुभपरम्। अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं। धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं। सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। पिण्डज प्रवरारूढा चण्डकोपास्त्रकैर्युता। प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। आपदुद्धारिणी त्वमहि आद्या शक्तिः शुभपरम्। अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं। धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्।
नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। पिण्डजप्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। आपदुद्धारिणी त्वमहि आद्या शक्तिः शुभपरम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। पिण्डजप्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। आपदुद्धारिणी त्वमहि आद्या शक्तिः शुभपरम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। पिण्डजप्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। आपदुद्धारिणी त्वमहि आद्या शक्तिः शुभपरम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। पिण्डजप्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। आपदुद्धारिणी त्वमहि आद्या शक्तिः शुभपरम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। पिण्डजप्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। आपदुद्धारिणी त्वमहि आद्या शक्तिः शुभपरम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं
धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। पिण्डजप्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। आपदुद्धारिणी त्वमहि आद्या शक्तिः शुभपरम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। पिण्डजप्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। आपदुद्धारिणी त्वमहि आद्या शक्तिः शुभपरम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। पिण्डजप्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। आपदुद्धारिणी त्वमहि आद्या शक्तिः शुभपरम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। पिण्डजप्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। आपदुद्धारिणी त्वमहि आद्या शक्तिः शुभपरम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। पिण्डजप्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। आपदुद्धारिणी त्वमहि आद्या शक्तिः शुभपरम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्।
चंद्रमुखी इष्टदात्री इष्टं मंत्रस्वरूपिणीं धनदात्री आनंददात्री चंद्रघंटे प्रणमाम्यहं नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चंद्रघंटे प्रणमाम्यहं या देवी सर्वभूतेषु मां चंद्रघंटारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। पिण्डज प्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता आपदुद्धारिणी त्वमहि आद्या शक्तिः शुभपरम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं चन्द्रमुखी इष्टदात्री इष्टं मंत्रस्वरूपिणीं धनदात्री आनंददात्री चंद्रघंटे प्रणमाम्यहं नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चंद्रघंटे प्रणमाम्यहं या देवी सर्वभूतेषु मां चंद्रघंटारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। पिण्डज प्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता आपदुद्धारिणी त्वमहि आद्या शक्तिः शुभपरम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं चन्द्रमुखी इष्टदात्री इष्टं मंत्रस्वरूपिणीं धनदात्री आनंददात्री चन्द्रघण्टे प्रणमाम्यहं नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहं या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। पिण्डज प्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता आपदुद्धारिणी त्वमहि आद्या शक्तिः शुभपरम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं चन्द्रमुखी इष्टदात्री इष्टं मंत्रस्वरूपिणीं धनदात्री आनंददात्री चन्द्रघण्टे प्रणमाम्यहं नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहं या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। पिण्डज प्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता आपदुद्धारिणी त्वमहि आद्या शक्तिः शुभपरम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं चन्द्रमुखी इष्टदात्री इष्टं मंत्रस्वरूपिणीं धनदात्री आनंददात्री चन्द्रघण्टे प्रणमाम्यहं नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहं या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। पिण्डज प्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता आपदुद्धारिणी त्वमहि आद्या शक्तिः शुभपरम्
अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीम्। धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। या देवी सर्वभूतेषु मा चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। पिण्डजप्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। आपदुद्धारिणी त्वमहि आद्या शक्तिः शुभपरम्। अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीम्। धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। ॐ देवी चन्द्रघण्टायै नमः।